सुप्रभातम् अभिवादये अहमस्मि नीतीश भारद्वाजः अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ताप्रसारणे सर्वादौ प्रमुखाः वार्ताः। प्रधानमन्त्री मोदी अद्य वाराणसी यात्रायां गच्छेत्। देशाय शताधिक-600-कोटिरूप्यकाणां विकासपरियोजनानाम् उपायनम्। महाराष्ट्र झारखंड राज्ययोः निर्वाचनार्थं कांग्रेस दलस्य केन्द्रीय निर्वाचन समितेः उपवेशनमद्य। झारखंड राज्याय भाजपा दलेन ख्यापिता 66 प्रत्याशिनां सूचिः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अफ्रीका महाद्वीपीय देशत्रयाणां सफलयात्रानन्तरं स्वदेशं प्रत्यागच्छत्। अनेकेषु सहमतिषु अभवत् हस्ताक्षरम्। स्वकीये पैतृके गृहे ड्रोन इत्येतन्माध्यमेन कृतस्य आक्रमणस्य पश्चात् इस्राएल् देशस्य प्रधानमन्त्री नेतन्याहु उक्तवान् यत् मम हत्यायाः प्रयासः हिज्बुल्लाह इत्येतस्य प्रियः दोषः संवृत्तः। बेंगलुरु निकषस्पर्धायाः अन्तिमदिवसे न्यूजीलैंड दलाय जेतुं 7,100 धावनाङ्कानाम् अपेक्षा। भारतस्य विजयाय 10 स्तोभानाम् आवश्यकता। वार्ताः विस्तृतीकृताः। प्रधानमन्त्री मोदी अद्य वाराणसी यात्रायां गच्छेत्। देशाय शताधिक-600-कोटिरूप्यकाणां विकासपरियोजनानाम् उपायनं समर्पयेत्। यत्र शङ्करनेत्रचिकित्सालयस्य अथ अनेक विमानपत्तनानां समारम्भपराः परियोजनाः अपि ततः एव आरभेत। मध्यप्रदेशः अद्य 6 विमानस्थानकेन उपायनीक्रियते। तत्र प्रधानमन्त्री नरेन्द्र मोदी रीवा विमानस्थानकस्य उद्घाटनं कुर्यात्। प्रधानमन्त्री मोदी वाराणसीतः आभासीयमाध्यमेन विमानस्थानकस्य उद्घाटनं कुर्यात्। एतस्मिन् अवसरे राज्यस्य मुख्यमन्त्री मोहन यादवः रीवा विमानस्थानके उद्घाटनसमारोहे सम्मिलितः भवेत्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः देशत्रयाणाम् अर्थात् अफ्रीका महाद्वीपीय देशानां अल्जीरिया, मॉरिटानिया, मलावी देशानाम् आधिकारिकयात्रानन्तरं गतरात्रौ भारतं प्रत्यागच्छत्। राष्ट्रपतेः अनया यात्रया एतैः त्रयैः देशैः सह द्विपक्षीयसम्बन्धाः सुदृढाः भविष्यन्ति। सहैव आर्थिकव्यापारसहमतयः अपि तत्र जाताः। झारखण्डे विधानसभा निर्वाचनं निध्याय कांग्रेस झामुमो इत्यनयोः दलयोः मध्ये आसन्दानां विभाजनविषये सहमतिः निर्मितास्ति। कांग्रेस दलस्य झारखण्ड प्रभारी गुलाम अहमद मीर इत्येषः भवेत्। मुख्यमंत्री हेमंत सोरेनः अथ अनेके नेतारः संयुक्तवार्ताहरसम्मेलने एतस्य घोषणां कृतवन्तः। सः अवदत् यत् कांग्रेस झामुमो दले 70 आसनेषु सम्मिल्य निर्वाचने भवेताम्। अवशिष्टानाम् आसनानां सूचना शीघ्रमेव ख्यापयिष्यते। अन्येषाम् आसनानां कृते विचारविमर्शः भविष्यति। शीघ्रमेव तस्य घोषणा भविष्यति इति। महाराष्ट्रे निर्वाचनसज्जतानां मध्ये वंचित बहुजन आघाड़ी इत्यस्य प्रमुखः प्रकाश आम्बेडकरः शरद पवारं गभीरारोपैः आक्षिप्तवान्। प्रकाश आम्बेडकरः उक्तवान् यत् शरद पवारः 88-900तमाब्दतः 1990-तमाब्दं यावत् मुख्यमन्त्रीपदे यदा आसीत् तस्मिन् समये सः दुबईनगरे कुख्यातेन आततितायिना दाऊद इब्राहिम इत्यनेन सह मिलितवान् आसीत्। के सामने एक तथ्य रखा है कि 1988-1991 तक शरद पवार मुख्यमंत्री थे। इस दरमियान उन्होंने लंदन का दौरा किया। उनका दौरा ऐसा था कि लंदन से वो इंडिया से लंदन गए, 2 दिन रुके, वहाँ से कैलिफोर्निया गए। कैलिफोर्निया में उनकी एक मीटिंग हुई। कैलिफोर्निया की मीटिंग के बाद वो लंदन आए, 2 दिन और रुके। लंदन के बाद वो दुबई आए। दुबई में जो है उनकी दाऊद इब्राहिम के साथ में बैठक हुई, मिली उनसे, और वहीं से फिर वो दोबारा लंदन गए और लंदन से इंडिया आए। हम यही सवाल पूछते हैं कि केंद्र सरकार ने
ये जो मीटिंग हुई इसको सैंक्शन दिया था, और सैंक्शन दिया था तो इसका रिपोर्ट सेंट्रल गवर्नमेंट के पास हो तो वो उसको पब्लिश करे, ऐसी एक परिस्थिति है। बिहार राज्यस्य आरक्षिबलेन महती सफलता अवाप्तास्ति। जमुई आरक्षिदलेन केन्द्रीयार्धसैनिकबलस्य साहाय्येन एकः नक्सलवादी निगडितः। त्रिभिः नामभिः कुख्यातः नक्सलवादी सुनील कोड़ा, अभिजीत कोड़ा किंवा मतलू कोड़ा इत्येषः दीर्घकालं यावत् आरक्षिबलस्य निगडनेन आयातः। एतस्मिन् विषये सूचनां ख्यापयन् आरक्ष्यधीक्षकः चन्द्रप्रकाशः उक्तवान् यत् जमुई जनपदस्य सीमवर्ती नक्सलक्षेत्रेषु नक्सलगतिविधीनां सूचना प्राप्ता आसीत्। तदनन्तरं नक्सलवादी सुनील कोड़ा इत्येषः गृहीतः। SAC जो है स्पेशल एरिया कमेटी, जो पूर्वोत्तर बिहार और पूर्व झारखंड की स्पेशल एरिया कमेटी, उसके एक सदस्य है जिनका नाम सुनील कोढ़ा है, उर्फ अभिजीत भी है और उर्फ मतला कोढ़ा है। ये जो है हमारे इस क्षेत्र में आए हुए हैं और ये जो है यहाँ पर नक्सल गतिविधि को अंजाम देने की कोशिश कर रहे हैं। कल गहन छापेमारी की और इसी छापेमारी के क्रम में जो है मतला कोढ़ा को जो है गिरफ्तार किया गया है। और ये मतला कोड़ा के बारे में आपको और भी इसमें मैं बता दूं कि ये एक बहुत ही हार्डकोर क्रिमिनल रहा है। इसके ऊपर जो है 7 क्रिमिनल केसेस पूर्व से दर्ज थे और इसके साथ ही जो है इसके ऊपर बिहार सरकार ने इसकी गिरफ्तारी हेतु जो है 2 लाख का इनाम जो है घोषित कर रखा है। राममन्दिर प्राणप्रतिष्ठानन्तरम् एषः प्रथमः विशिष्टः दीपोत्सवः आयोजितः भवेत्। एतस्मिन् अवसरे राममन्दिरात् सरयू-तटपर्यन्तं दीपोत्सवस्य भव्यता दृश्यमाना भवेत्। वस्तुतः तत्र दीपोत्सवः 3 दिवसेषु नाम अक्टोबर् मासस्य 28, 29, 30 च दिनाङ्केषु आयोजितः स्यात्, परन्तु अक्टोबर् मासस्य 30 दिनाङ्के विशेषदीपोत्सवत्वेन आचरितः भवेत्। तावद् एतदर्थं तत्र सज्जता आरब्धा अस्ति। 55 घट्टेषु विश्वकीर्तिमाननिर्माणोद्देश्येन सह तत्र 28 लक्षाधिकाः दीपाः प्रज्वालिताः भविष्यन्ति इति संसूच्यते। दीपानां प्रज्वालनार्थम् अवध विश्वविद्यालयस्य 30,000 स्वयंसेवकाः अथ झारखण्डस्य 50,000 आदिवासिनः प्रतिभागितां कुर्युः। दिल्ल्यां पुनरपि वायुप्रदूषणस्य आधिक्यं दृश्यते। ह्यः अपि वायुप्रदूषणस्य दुष्प्रभावः दिल्ल्याम् अथ एतत्समीपस्थेषु नगरेषु च स्पष्टतया अनुभूतं गतः। देशस्य राजधान्यां वायोः शरीरे अपि विषवत् दुष्प्रभावं जनयति। एतस्मात् कारणात् अत्रत्यानां जनानां नेत्रेषु दाहः, कण्ठवेदना इत्यादि समस्याः अपि दृष्टिपथे आयाताः। समग्रतः दिल्ल्यां वायुगुणवत्ता सूचकाङ्कः पुनरपि क्षतिकारकस्तरे पञ्जीकृतः जातः अस्ति। दिल्ल्याम् एकत्र वायुप्रदूषणस्य वर्धनेन स्थितिः चिन्ताकरी जाता एव। अपरत्र यमुना नदी अपि जलगतप्रदूषणकारणात् सङ्कटापन्ना अस्ति। कालिन्दीकुञ्जे तु यमुनाजले श्वेतफेनकस्य एव आधिक्यं दृष्टिगतमभवत्। आगामिनः सूर्यषष्ठीपर्वणः पूर्वं यमुनानद्यां श्वेतविषफेनकस्य विस्तारेण सूर्यषष्ठीपर्वणः भक्तानां चिन्ता वर्धिता अस्ति। एवं सम्प्रति दिल्ल्यां वायौ जले च विषप्रसारः अनुभूयते एव। हिजबुल्लाह इत्येतेन लेबनान् देशात् इस्रायेल् देशस्य एकस्मिन् भवने ड्रोन् इत्येतन् माध्यमेन आक्रमणं कृतमस्ति। इस्रायेल् देशस्य हाइफा केसरिया तत्र क्षेत्रे एतत् आक्रमणं जातमस्ति। एतस्य आक्रमणस्य माध्यमेन प्रधानमन्त्रिणः नेतन्याहु इत्येतस्य पैतृकगृहस्य ध्वंसनाय प्रयत्नः कृतः आसीत्। इस्रायेल् देशस्य सुरक्षाबलीयैः एतस्य आक्रमणस्य पुष्टिः कृता। अथ उक्तं यत् ड्रोन् इत्येतत् मुक्तक्षेत्रे पातितं, तत्र न काचन अपि क्षतिः जाता इति। इस्रायेल् देशस्य सेनानुसारेण लेबनान् देशात् हाइफा क्षेत्रस्य समीपं 3 ड्रोन् यानानि आगतानि, येषु 2 एव परिज्ञाते अवरुद्धे च। तृतीयेन ड्रोन् यानेन तु कैसरिया इत्येतस्य एकस्मिन् भवने प्रहारः कृतः। तत्र विस्फोटः अतीव प्रबलः जातः इति प्रत्यक्षदर्शिनः पुष्टिं कृतवन्तः। एतन्मध्ये स्वकीये पैतृकगृहे ड्रोन् इत्येतन् माध्यमेन कृतस्य आक्रमणस्य पश्चात् इस्रायेल् देशस्य प्रधानमन्त्री नेतन्याहु उक्तवान् यत् मम हत्यायाः प्रयासः हिजबुल्लाह इत्येतस्य बृहन् दोषः संवृत्तः।
रष्या यूक्रेन देशयोः मध्ये युद्धविरामस्य विषये प्रधानमन्त्रिणा नरेन्द्रमोदिना कृतस्य उपक्रमस्य प्रशंसां रशिया देशस्य राष्ट्रपतिः व्लादिमीर् पुतिन् इत्यसौ कृतवान्। असौ अवदत् यत् संयुक्तराज्यामेरिका सहिताः सर्वे पाश्चात्यदेशाः युद्धमभिलक्ष्य यूक्रेन देशस्य समर्थनं कुर्वन्ति, परं भारतीयप्रधानमन्त्री युद्धस्य विषये चिन्तां प्रकटयति, यत् नूनं प्रशंसनीयमस्ति। एतदालक्ष्य पुतिन् इत्यसौ प्रधानमन्त्रिणं नरेन्द्रमोदिनं प्रति विशेषरूपेण आभारभावं प्रकटितवान्। भारत न्यूजीलैंड दलयोः मध्ये क्रीड्यमानायाः क्रिकेट क्रीडायाः प्रथमनिकषस्पर्धायां चतुर्थदिवसस्य समापनकाले न्यूजीलैंड दलेन स्वीया द्वितीया पाली आरब्धा। न्यूजीलैंड दलसमक्षम् अधुना विजयाय 7+100 धावनाङ्कानां लक्ष्यं विनिर्धारितमस्ति। इतः पूर्वं द्वितीयपाल्यां भारतीयदलेन भद्रतरप्रदर्शनं विधाय 62+400 धावनाङ्काः समर्जिताः। भारतस्य कृते सरफराज खान, ऋषभ पंत इत्येतयोः मध्ये चतुर्थस्तोभार्थं 77+100 धावनाङ्कानां सहभागिता जाता। सरफराज खान इत्यसौ 50+100 धावनाङ्कान् समर्ज्य निकषस्पर्धायां स्वकीयं प्रथमं शतकं समर्जितवान्। तावत् ऋषभ पंत इत्यसौ एकधावनाङ्कनैयून्यं शतकं न समर्जितुम् अभवत्। एतयोः अतिरिक्तं यशस्वी जायसवालः 35 धावनाङ्कान्, रोहित शर्मा 52 धावनाङ्कान्, विराट कोहली च 70 धावनाङ्कान् समर्जितवन्तः। प्रियदर्शकाः, वार्तावल्याः अभिनवस्य अङ्कस्य पुनः प्रसारणं भवन्तः अद्य यथासमयं नाम प्रातः 7:30 वीक्षितुं शक्नुवन्ति। एतत् शास्त्रीयभाषा ज्ञानं च केवलं शिक्षाक्षेत्राय सीमितं न भविष्यति, सर्वक्षेत्रेषु सीमितं भवति। वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।